मध्वायुक्तादीयज्ञापाता वाविभूतं प्राकाजूतज आभिरक्षादित्माना प्राजाः उपखापुरुधा विराजति कीर्तियञ्जाता वेदातं देवं वहन्ति केताः प्रेषेभ्यवाय सूर्यं येनापावकाक्षाता भुनन्यन्तं जाना अनुकं पारुणा पश्याति दैव्यावधुवर्जो आगातगोरातेन सूर्यत्वाचा मध्वादिन्यग्भूतामञ्जाते तं रत्नाथायं पेणश्चितरन् देवानां तं रत्नाथा पूर्वथा पिशवाते माताज्ये ठातातिं बालेहि कादकुस्वर्पीदं प्रतीतीनं प्रेदानन्दोहते धूनिमाशु दयन्तामानुयातु प्रदासे अयं पेनश्च दायत्रश्नीरपाद्यो जरायु राजगपिमाने इमामापाग्गुसङ्गमे सूर्यस्यागे च न पिपरामतिभिर्हन्ति चितरन् देवानामुदगादरीकं चक्षुः पितरस्य पारुणस्याग्नेः अप्राद्यावतिवि अन्तरिक्षगो सूर्य आत्मा जागतस्तुतश्च आन ईरावृत्तिदाथे दूतस्य पिशवानाराः साविता देव एतु अपि यथा जुवानो मत्सथानो पिशवन् जागदाभिभित्वे मानीखा जारतियागच्छत्रितराहन्नुदागा आभिसोर्जा सर्पं तादिन्द्राते पाशे तारान्पिशवादादेशतोज्योतिष्प्रेण विशरामाभासीलोचनं तत्सूर्यस्यादेवत्वन्तन्माहितवं मध्या संजाभारा जलेदायुक्ताः रीताः साधुस्थात्रात्रिपासुस्तानुते श्रीमस्मै तन्मितरस्य पारुणस्याभिचक्षे सूर्यरूपं प्रेणुते द्यो रूपस्थे आनन्दामन्यतरुषाद्यापाजाः कृष्णामन्यद्धारी जाबारादियामाः आसि महस्ते पातो महिमा पाणस्यातेऽर्था देवामाः आसि वत्सोर्दशरावसामाः आसि सतरा देवामाः आसि मन्ना देवानामासुजाः पुरोहितोऽपि भुज्योतिरादाभ्यं सायन्त इव सूर्यं पिशवे नरस्याक्षता वसूनि जाते जनमान ओदसा उदिता सूर्यस्यानि रघुहासाः पिपेताग्नि
वीरावद्यात् तन्नो मितरो वरुणो मामहन्ता मादितिः सिन्धुः पृथिवी उदतियोः आकृष्णेन रजसा प्रस्तमानो